अत्र ई पाठशालायां समुपस्थितानां तत्र भवतां समेषां स्वागतम्। इदानीं विषयः विद्यते ज्योतिषगणितं पत्रञ्च काष्ठं सूर्यसिद्धान्तस्य उत्तरार्धः। पाठस्तु पञ्चविंशः। तत्र भुजकोट्यादि साधनं विषयः विद्यते। अस्य पाठस्य उद्देश्यं विद्यते छात्राः ग्रहाणाम् उदयास्ते ज्ञानम् अनेन पाठेन प्राप्स्यन्ति। कालांशज्ञानवशात् चन्द्रबिम्बस्य उदयास्ते ज्ञानं भविष्यति। चन्द्रस्य दृश्यादृश्यभागव्यवस्थायाः ज्ञानं प्राप्स्यति। चंद्र सिंहोत्पत्ति विषये दक्षो भविष्यति। चंद्र सिंहोन्नति साधने भुजकोट्यादीनां विषये पटुः भविष्यति। अस्य पाठस्य परिचयः एवं विद्यते। आकाशे सूर्य एव तेजसां गोलकः। तदितराणि सर्वाण्यपि ग्रहबिम्बानि अनुज्वलानि सन्ति। चन्द्रबिम्बस्य रविबिम्बात् अल्पत्वात् चन्द्रबिम्बोपरि रविकिरणानां पातेन सूर्याभिमुखम् अर्धाधिकं बिम्बं शुक्लम् अर्धाल्पं च स्वच्छायान्तर्गतो भवति। यतो हि भूस्थानां जनानां कृते चन्द्रबिम्बस्य अर्धाल्प भाग एव दृश्यः न तु अर्धाधिकः। अतः चन्द्रबिम्बस्य स एव भागो प्रकाशितो भवति यस्योपरि रविकिरणाः पतन्ति। किञ्च अमान्ते रविबिम्बस्य चन्द्रबिम्बोपरि भागे कक्षायाङ्गतत्वात् सहैव स्थितत्वाद् वा चन्द्रस्य ऊर्ध्वखण्डं प्रकाशितम् अस्माकं दृश्यभागः तदधः खण्डम् अप्रकाशितं च दृश्यते। एतस्मादेव कारणात् अमान्तकाले चन्द्रबिम्बस्य अस्माकं दृश्यभागे शुक्लाभावो भवति। पूर्णान्तकाले च सूर्यचन्द्रयोरन्तरं खड्राशितुल्यं भवति। तत्र सूर्यचन्द्रबिम्बयोः परस्परं सम्मुखस्थितत्वात् अस्माकम् अभिमुखं सम्पूर्णमपि दृश्यचन्द्रबिम्बं प्रकाशितं दृश्यते। यथोक्तम् आचार्येन सूर्यादधस्थस्य विधोरधस्तमर्धानुदृश्यं सकलाशितं स्यात् दर्शेथ भार्धान्तरितस्य शुक्लं तत्पौर्णमास्यां परिवर्तनेन। चन्द्रबिम्बस्य गोलकत्वात् तदर्धाल्पे शुक्ले शुक्लस्य प्रान्तयोः आकृतिः शृङ्गवत् दृश्यते। यथा हि शुक्लपक्षे द्वितीयायां तृतीयायां वा तिथौ चन्द्रकलायाः या आकृतिः स्यात् सा मध्यभागाद् यदि विखण्ड्यते तदा तत्र द्वे शृङ्गे स्याताम्। एतादृशस्य सिंहस्य उत्पत्तिः अर्धाल्पे शुक्ले एव सम्भवति। तेन तदानीमेव सिंहोन्नतेर्विचारस्य अवसरः न तदन्यकाले इति। तत्रादौ वास्तवदृश्यवृत्त शुक्लवृत्तयोः विचारः प्रस्तूयते। अस्माकं भूपृष्ठस्थानात् दृष्टिस्थानाद् वा चन्द्रबिम्बं परितः कृताभिः स्पर्शरेखाभिः स्पृष्टचन्द्रबिम्बस्य यद् वर्तुलाकृतिर्दृश्यते तद्वास्तवदृश्यवृत्तं। सूर्यचन्द्रबिम्बयोः क्रमस्पर्शरेखाकरणेन च चन्द्रस्य सूर्याभिमुखं यदर्धाधिको भागो शुक्लो भवति तदेव वास्तवशुक्लवृत्तमिति कथ्यते। तत्र वास्तवदृश्यवृत्तस्य अर्धाल्पशुक्लावसरे
चंद्रबिंबस्य उज्ज्वलयोः श्रृंगयोर् मध्ये एकतरो उन्नतः अन्यश्च नतो भवितुमर्हति। तदुभयोः श्रृंगयोर् मध्ये एकतरस्योन्नतिः श्रृंगोन्नतिरिति कथ्यते। तत्र श्रृंगोन्नति साधनार्थं मासादो मासान्ते च उदयास्तकालिक श्रृंगोन्नति संभवकाले चंद्रार्कौ स्पष्टौ कृत्वा चंद्रस्य स्पष्ट क्रांतिः उदयास्त लग्नोन्नति घटिकादिभ्यः पूर्वं चंद्रशंकुसाधनं कृतं। ततः इष्टकाले रात्रिशेख रात्रिगत घटिका वा जास्ता अधोलोकाभिप्रायिकाः अतो रवेरप्यधः शंकुः साधनीयः ततश्च शंकुतलज्ञानार्थमनुपातः। यदि द्वादशकोटौ पलभाभुजः लभ्यते तदिष्ट शंकुकोटौ किमिति अत्र पलभा इष्ट शंकुगुणिता द्वादश भक्ता सति शंकुतलं प्राप्यते। एवं प्रकारेण शंकुमूल पूर्वापर सूत्रयोर दक्षिणोत्तरमंतरम भुजो भवति। अग्रा शंकुतलयो रेक दिशि योगेन भिन्न दिश्यंतरेण च भुजः संजायते। पुनः भुजः पुनः सूर्य चंद्रयोर भुजयो रेक दिश्यंतरेण भिन्न दिशि योगेन च स्पष्ट भुजो भवति। यदि चंद्र भुजे रवि भुजो शुध्यति तदा चंद्र दिग्गतः। यदि रवि भुजे चंद्र भुजो शुध्य चंद्र भुजः शुध्यति तदा विपरीत दिग्गतः स्पष्ट भुजो भवति। अत्र पारिभाषिक पदानि निम्नलिखितानि सन्ति। छायाकर्णः छायायाः अग्रभागात् कर्णरूपं शंकोर्मस्तकपर्यन्तभागस्य मापनमेवास्ति छायाकर्णः। पातः ग्रहकक्षायाः क्रान्तिवृत्तेन सह यत्र सम्पातो भवति तत्रैव ग्रहाणां पातस्थानं। वृत्तयोः सम्पातः सदैव स्थानद्वये एव भवति। वास्तवशुक्लवृत्तं दृष्टिस्थानात् शुक्लवृत्तस्य प्रतिबिन्दुकृत दिक्सूत्रवशात् शुक्लवृत्ताधारिका एका सूची जायते। सा च सूची दृश्यवृत्तभू धरातलेन छिन्ना सति जादृक् रूपं जाति तदेव दृश्यवृत्तभूतल परिणत शुक्लवृत्तस्य आकृतिर्जायते। अत्र इदं वृत्तचित्रं तावदवलोकनीयं। क्षेत्रस्य परिचयः एवं विद्यते। चं इति चंद्रबिंबं र इति सूर्यबिंबं चं र बिंबांतरसूत्रं भू प प स्वर विशिष्ट म पूर्वापर वृत्तं र प रविभुजः च प चंद्रभुजः चं य स्पष्टभुजः अतो मात्र चंद्रभुजः रविभुजहीनः अस्पष्टभुजः च य तुल्यः। अत्र मूलश्लोकः एवं विद्यते। अर्केन्दोः क्रान्तिविश्लेषो दिक्साम्ये ज्योतिरन्यथा तज्येन्दुरर्काद्यत्रासौ विज्ञेया दक्षिणोत्तरा। मध्याह्नेन्दुप्रभाकर्णसङ्गुणा यदि सोत्तरा तदार्कघ्नाक्षजीवायां शोध्यायोज्या च दक्षिणा। शेषं लम्बज्यया भक्तं लब्धो बाहुस्वदिङ्मुखः कोटिः शङ्कुस्तयोर्वर्गयुतेर्मूलं श्रुतिर्भवेत्। साम्प्रतम् अस्य व्याख्या प्रस्तूयते। सूर्यचन्द्र सूर्याचन्द्रमसो दिक्साम्ये एकस्मिन् नयने क्रान्तिविश्लेख विश्लेखितयोः क्रान्तिद्ययोरन्तरम् अन्यथा
भिन्ने अयने क्रांति ज्यो ज्योति कार्या तज्या शैव ज्या रूपा बोध्या असौ क्रांत्यंतरज्या क्रांति योगज्ञा वा अर्कात चंद्रो जत्र जस्यांग दिशी तद्दिका दक्षिणोत्तरा वा गेया। अर्थात क्रांति संस्कार ज्या चंद्र दिक्का भवती त्यर्थ सक्रांति संस्कार ज्या मध्यान्ह प्रभा कर्ण संगुण अहोरात्रस्य जनमध्यम सौमध्यान्ह। अर्थात सूर्यास्त कालस्तत्र चंद्रस्य जस्छाया कर्णस्तेन गुणिता सा यदि उत्तरा तदा अर्कघ्नाक्ष जीवायाम द्वादश गुणिताक्षज्ञायाम शोध्या अपास्या यदि च सा दक्षिणा तदा अर्कघ्नाक्ष जीवायाम योज्या। एवं प्रकारेण वियोगेन योगेन वा यच्छेखम तत् लम्बज्यया भक्तम कुर्या तदा लब्धः स्वदिङ्मुखः चंद्रदिक्कः। अर्थात सूर्या चंद्रो जस्यांग दिशि तद्दिक्क इत्यर्थः बाहुः भुजः स्यात् शंकुः द्वादशाङ्गुलप्रमाणः शंकुः कोटिः भवति तयोः बाहुकोट्योः वर्गयुतेर मूलं यत् सा श्रुतिः कर्णः भवेत् अस्योपपत्तिः एवं विद्यते। यद्यपि चंद्रबिम्बस्यार्धाल्पे शुक्ले मासादौ पश्चिमक्षितियासन्ने मासान्ते पूर्वक्षितियासन्ने श्रृङ्गोन्नतिसाधनं कर्तुं युज्यते परञ्च संहिताकारे मासाद्यपाद एव श्रृङ्गोन्नतिफलस्योक्तत्वात् आचार्येनापि पश्चिमक्षितियासन्नस्थे चंद्रे एव सूर्यास्तकाले श्रृङ्गोन्नतिसाधनार्थं भुजकोटिकर्णाः साध्यन्ते। अतो मध्याह्नेन्दुप्रभाकर्णसङ्गुणा इति यदुक्तं तत् समुपयुक्तमेव। तत्र रविन्दु तावत् एकस्मिन्नेव जाम्योत्तरवृत्तसमानान्तरधरातले प्रकल्प्य लघुछाया कर्णगोलीया भुजादयः साध्यन्ते। अत्र प्रथमं सूर्यास्तकाले सूर्यस्य क्षितिजगतत्वात् शङ्कुशङ्कुतलयोरभावात् तदग्रातुल्य एव शङ्कुमूलपूर्वापरसूत्रान्तररूपो रविभुजः रविक्रान्तिज्या ज्या रविक्रान्ति रक्रा ततो लम्बज्या त्रिज्या त्रिज्या अक्षज्या इति प्रथमं त्रिभुजम् अन्यच्च क्रांतिज्या कुज्या अग्रे अग्रेति द्वितीयं त्रिभुजम् अनयोः क्षेत्रयोः साजात्यात् अनुपातः क्रियते। यदि लम्बज्यायां त्रिज्या लभ्यते तदा रविक्रांतिज्यायां किमिति अग्रा प्राप्यते। एवं चंद्रस्य क्षितिजोर्ध्वगतत्वात् शङ्कुशङ्कुतलयोः सम्भावात् चंद्रस्य अग्राशङ्कुतलयोः संस्कारेण भुजः संजायते। चंद्रस्याग्रा तु चन्द्रकान्तिज्या त्रिज्यया गुणिता लम्बज्यया भक्ता तदा चंद्रस्य अग्रा भवति। एवं च अक्षज्या चंद्रशङ्कुना गुणिता लम्बज्यया भक्ता शङ्कुतलं भवति। अनयोः द्वयोः संस्कारेण चन्द्रभुजः एवं भवति त्रिज्या चन्द्रकान्तिज्या गुणिता तत्र धनर्णे भवतः अक्षज्या चन्द्रशङ्कुगुणिता भक्ता च लम्बज्यया। अत्रापि इदमवधेयं यत् रविभुज चन्द्रभुजयो रेकदिक्त्वे तयोरन्तरेण दिग्भेदे तयोर्योगेन रविचन्द्रयोर्जाम्योत्तरान्तर
रूपश्चंद्रस्य अस्पष्टो भुजः समायाति। पुनरन्योनुपातः यदि लंबज्यायां त्रिज्या लभ्यते तदा रविक्रांतिज्यायां किमिति अग्रा लभ्यते। सूर्यास्त समये सूर्य संकोर अभावात् शंकुतलस्यापि अभावो भवति, अतोत्र अग्रा एव रविभुजः रविचंद्रयोः संस्कारेण स्पष्ट भुजो भवति। अतश्चंद्रभुजः तत्र धनर्णः सूर्यभुजः अस्पष्ट भुजतुल्यः संजायते। एवं अस्पष्ट भुजस्तु तावत् त्रिज्या क्रांतिज्या गुणिता, तत्र धनर्णं भवति अक्षज्या चंद्रशंकुगुणिता, तत्र च धनर्णं भवति त्रिज्या सूर्यक्रांतिगुणिता, भक्ता च लंबज्यया, तस्य स्वरूपं एवं संजायते। त्रिज्या चंद्रक्रांति धनर्ण सूर्यक्रांतिगुणिता लंबज्या भक्ता, तत्र धनर्णं क्रियते अक्षज्या चंद्रशंकुगुणिता लंबज्या भक्ता, तत्र अनुपातः एवं भवति। यदि चंद्रशंकौ त्रिज्या तदा द्वादशभिः किमिति चंद्रछायाकरणः। त्रिज्याकरणे स्पष्टभुजस्तदा चंद्रछायाकरणे किमिति भवति स्पष्टभुजः चंद्रछायाकरणगुणितः त्रिज्या भक्तः, तत्तुल्यं भवति त्रिज्या चंद्रक्रांतिज्या धनर्ण सूर्यक्रांतिज्या गुणिता लंबज्या भक्ता, तत्र धनर्णं विधीयते अक्षज्या चंद्रशंकुगुणिता छायाकर्णगुणिता लंबज्या भक्ता, तत्र सर्वेषां भागहारः त्रिज्या, स तु तुल्यः संजायते त्रिज्या चंद्रक्रांतिज्या धनर्ण भूता सूर्यक्रांतिज्या सूर्यक्रांतिज्या गुणिता छायाकर्णेन लंबज्या त्रिज्योर्घातेन भक्ता, तत्र धनर्णं क्रियते अक्षज्या चंद्रशंकु छायाकर्णानां गुणनं भागश्च तत्र त्रिज्या लंबज्ययोः। अत्र द्वितीय भागे छायाकरणस्य रूपांतर ग्रहणेन तावत् एवं प्रजायते तावत् स्वरूपम्। चंद्रक्रांतिज्या तत्र धनर्णा सूर्यक्रांतिज्या, तत्र तावत् त्रिज्या गुणिता छायाकरण गुणिता च, भक्ता पुनः त्रिज्या लंबज्ययोर्घातेन, तत्र धनर्णं भवति अक्षज्या चंद्रशंकुगुणिता त्रिज्या गुणिता पुनश्च द्वादशगुणिता, तत्र भाजकः त्रिज्या गुणिता लंबज्या गुणिता चंद्रशंकुः, तत्तु छायाकर्ण गुणिता चंद्रक्रांतिज्या सूर्यक्रांतिज्या लंबज्या भक्ता, तत्र धनर्णं भवति अक्षज्या गुणिता द्वादश भक्ता लंबज्यया, स तु समः संजायते छायाकर्ण गुणिता चंद्रक्रांति युक्त सूर्यक्रांति भक्ता लंबज्या, तत्र धनर्णं भवति अक्षज्या गुणिता द्वादश लंबज्या भक्ता। एवं तत्तु समः संजायते छायाकरणः चंद्रक्रांति सूर्यक्रांत्योर्धनर्णमानेन गुणिता, तत्र धनर्णं विधीयते अक्षज्या द्वादशयोर्घातः, विभज्यते च लंबज्या तदा स्पष्टभुजः स्यात्। अत्र विशेषः प्रस्तूयते। तत्र रविन्द्रोरेकस्मिन् सौम्यदिक्त्वे यदि रविक्रांतितश्चंद्रक्रांतिः अल्पा त
तदा रवितश्चंद्रो दक्षिणे भवे। अतो द्वितीयं दक्षिणं प्रथम खंडे धनं कर्तव्यं। तत्रैव यदि रविक्रांतितः चंद्रक्रांतिः अधिका तदा चंद्रो रवेरुत्तरे भवेत्। अतो द्वितीयं खंडं उत्तरं प्रथम खंडे ऋणं कर्तव्यं। तयोरेकस्मिन् जाम्यदिक्त्वे यदि रविकांती रधिका चंद्रक्रांतितः स्यात् तदा रवेरुत्तरो रुत्तरे चंद्रः। अतस्तत्र प्रथम खंडे द्वितीयं खंडं ऋणं कर्तव्यम्। एवं यदि तत्र रविक्रांतितः चंद्रक्रांतिरधिका तदा रवेश्चंद्रो जाम्ये। अतस्तस्य तत्र प्रथम खंडे द्वितीयं खंडं धनं कुर्यादिति स्पष्टमेव। एवं रवेश्चंद्रो यद्दिशि तद्दिक्को भुजः। अतस्तुल्यदिशि क्रांतियोरन्तरं भिन्न दिक्त्वे योग इति क्रांति संस्कारोपि रविन्द्रोर् दक्षिणोत्तर ज्ञानार्थम् उपयुक्त एव। आचार्योक्तं अयं भुजः जतश्छायाकरणगोलीयः अतः कोटिर्द्वादशाङ्गुलः शङ्कुरेव। अतो भुजकोट्योर्वर्गयोगपदमितः कल्पितरविचन्द्रकेन्द्रान्तरं लघुक्षेत्रे कर्ण इति सर्वं निर्वाद्यम्। श्रृङ्गोन्नतौ भुजसाधनम्। श्रृङ्गोन्नतिसम्भवावसरे क्षित्याधरः सत्त्वात् रवेः सब रविशङ्कु रथो भवति। अत्र गोलविपर्ययः शङ्कुसाधने समुचित एव। क्षित्याधरः सोदयास्तादिसूत्रसन्निवेशवैपरीत्यात्। शङ्कुर्नाम अत्र ग्रहबिम्बकेन्द्रात् क्षितिजधरातलोपरि लम्बसूत्रम्। पुनश्च द्वादशकोटिः पलभाभुजः तदा शङ्कुकोटौ किमत्यनुपातेन जातं शङ्कुतलं पलभा शङ्कुना गुणितः द्वादशभक्तः तदा शङ्कुतलं लभ्यते इति। शङ्कुतलं रव्युद्यास्तकाले यदा सिंहोन्नतिस्साध्या तदा क्षितिजे रविस्थित्या शङ्कुशून्यमितः। अतः शङ्कुसाधनस्य तत्र नावश्यकता भवति। एवञ्च धरर्णा रव्यग्रा रविशङ्कुतलं यदा रविभुजः चन्द्राग्रा धनर्णा शङ्कुतलं चन्द्रभुजसमस्यात्। क्षेत्रम् अत्र अवलोकनीयम्। क्षेत्रपरिचयः एवं विद्यते। चं रविबिम्बं र रविबिम्बं भू भूबिम्बकेन्द्रं भू प स्वरविशिष्ट प म पूर्वापरसूत्रं चं प चन्द्रभुजः र प सूर्यभुजः चं र बिम्बान्तरसूत्रं य प र प समानान्तरत्वात् समः। अत्र भुजूनां शङ्कुमूलपूर्वापरसूत्रान्तरं लम्बरूपं क्षितिजे सोदयास्तसूत्रपूर्वापरसूत्रान्तरं शङ्कुमूलशोदयास्तसूत्रान्तरं शङ्कुतलं क्षितिजे। अतः अग्राशङ्कुतलयोः संस्कारेण भुजमानम् उपलभ्यते। ततश्चन्द्रभुजः रविभुजरहितः स्पष्टभुजसमः। एवम् एकपार्श्वे सूर्यचन्द्रयोः शङ्कुमूलं किन्तु भिन्नपार्श्वेऽपि तदाधोक्षेत्रं द्रष्टव्यम्। क्षेत्रम् अवलोकनीयं तावत्। इदानीं क्षेत्रपरिचयः प्रस्तूयते। भू भूकेन्द्रं चं चन्द्रबिम्बं च भूस्वरविशिष्टचन्द्रभुजः र रविकेन्द्रं
मूढ़ रविभुजा मूढ़ भूस्वर विशिष्ट नौ समह रविभुज तुल्य भू भूस्वर विशिष्ट मूट पूर्वापर सूत्रम अत्र चंद्र शंकु मूलात चम स्वर विशिष्ट भू चंद्र भुज तुल्य रवि शंकु मूलाच रू बराबर रवि भुज नौ भूस्वर विशिष्ट सम तत्र चंद्र भुज रवि भुजेन युक्त अस्पष्ट भुज सम स च नौ च सम परंचात्र जदा रवि भुजान न्यूनश्चंद्र भुजस्तदा रवि भुज चंद्र भुजेन रहितः अस्पष्ट भुज समः परंच तत तत्र विपरीता एव दिक्स्यात् इति श्रृंगोन्नतौ कोटि साधनम् द्रष्टव्यमत्र क्षेत्रम् क्षेत्र परिचय एवं विद्यते चं चंद्रबिंबम् र रविबिंबम् च मु चंद्रशंकुः र भू रविशंकुः अतः र भू मु स्वर विशिष्ट ल समः स तु रविशंकु समः र ल मु स्वर विशिष्ट भू तुल्यः स च अस्पष्ट भुज समः चंग्र बिम्बांतर सूत्र मात्र कारणः अत्र चंद्रशंकुः रविशंकु युक्तः कोटिः स च चंग ल समः कोटिवर्गः भुजवर्गेन युतः कर्णवर्गः तन्मूलं कारणः रविन्दोर्बिम्बान्तरसूत्रम् एतेषां भुजकोटिकर्णानां स्वरूपं क्षेत्रेण ज्ञायते च मूस्वरविशिष्ट तत्र युक्तः मूस्वरविशिष्ट ल स तु चंग ल समः चंद्रशंकुः रविशंकुयुक्तः कोटिः स्पष्ट भुजः मु भूस्वर विशिष्ट र ल समः अतः च ल वर्ग र ल वर्गेन युतः तन्मूलं र च तुल्यः स च कोटिवर्गः भुजवर्गेन युतः तन्मूलं कर्णसमः रविन्दोर्बिम्बान्तरसूत्रम् सारांशिका अत्र एवं विद्यते वस्तुतः स्वगोलस्थयोः रविन्दोर्जत्केन्द्रान्तरं स एव शृङ्गोन्नत्युपयुक्तो वास्तवकारणः तदर्थे रविचन्द्रयोः केन्द्रगत पूर्वापरसमानान्तरधरातलयोर्जलम्बरूपं जाम्योत्तरमन्तरं तयोः क्रान्तिज्यासंस्कारतुल्यं तावन्मितः क्षितिजे किल भुजः तयोः केन्द्रगत जाम्योत्तरवृत्तसमानान्तरधरातलयो लम्बरूपं पूर्वापरमन्तरं कोटिः अनयोर्वर्गयोगपदमितः तयोः शङ्कुमूलान्तरं किल कारणः अयमेव कारणः शङ्कुमूलान्तररूपः वास्तवो भुजः यदा सूर्यास्तकाले रविशङ्कोरभावात् केवलं चन्द्रशङ्कुः रविचन्द्रकेन्द्रगत गर्भक्षितिसमानान्तरधरातलयोः लम्बरूपमन्तरं कोटिः अनयोः भुजकोट्योर्वर्गयोगमूलं रविचन्द्रकेन्द्रान्तरं वास्तवकारणः इत्यस्य विशदो विचारो वास्तवचन्द्रसिंहोन्नतिसाधने द्रष्टुं शक्यते। धन्यवादाः। जयतु संस्कृतं। जयतु भारतम्।